रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हं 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 हसहंसं सकलदिशयशं रामदूतं नमामि। रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालं हं हं हं। हसहंसं सकलदिशयशं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चाभिभक्त्रं रं रं राजयोगं सकशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलविशयशं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हसहंसं सकलदिशयशं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चाभिभक्त्रं रं रं राजयोगं सकशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलविशयशं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं हं हं। अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हसहंसं सकलदिशयशं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलविशयशं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हसहंसं सकलदिशयशं रामदूतं नमामि। रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं रं राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं सं साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं हं हं। हसहंसं सकलदिशयशं रामदूतं नमामि। रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालं रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चाभिभक्त्रं रं रं राजयोगं सकशुभनिधिं सप्तभेतालभेद्यं रं रं राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खगरूपं त्रिभुवननिलयं देवतासुप्रकाश खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं इं इन्द्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं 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 सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्स्वरूपं सकलदिशयशं रामदूतं नमामि। सं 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 साक्षिरूपं विकसितवदनं पिङ्गलाक्षं सुरक्षं सं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयं सं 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 समवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं सं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हसहंसं सकलदिशयशं रामदूतं नमामि।